ಏತಾದೃಶೇಷು ಅವಸರೇಷು ಕಥಯಿತುಂ ಬಹು ಮನಸಿ ಭವತಿ ತದರ್ಥಂ ಅಪೇಕ್ಷಿತಾನಿ ಯೋಗ್ಯಾನಿ ವಚನಾನಿ ಬುದ್ಧೋ ನಾಯಾಂತಿ ಯತೋ ಹಿ ಭಾವಃ ಪರಿಸ್ಫುರತಿ ಭಾಷಾ ನ ಪ್ರತಿಭಾತಿ. ತಾದೃಶಃ ಅಸೌ ಸಂದರ್ಭ ಅಸ್ಮಾಕಂ ಜೀವನೇ ಬಹುವಾರಂ ವಯಂ ಅನುಭವಾಮಃ ಬಹುವಕ್ತುಂ ವಯಂ ಇಚ್ಛಾಮಃ ಯದಾ ತದಾ ಕಿಮಪಿ ಕದಾಚಿತ್ ವಕ್ತುಂ ನ ಶಕ್ನುಮಃ. ಕಾರಣಂ ವಿಲಕ್ಷಣ ಅನುಭವ ವಿಶೇಷಸ್ತತ್ರ ಕಾರಣಂ ಭವತಿ. ಸಂಸ್ಕೃತಸ್ಯ ನಾಮಸ್ಮರಣ ಮಾತ್ರೇಣ ಸಂಸ್ಕೃತಂ ಯೇ ಗಂಭೀರತಯಾ ಅಧೀತವಂತಃ ಸಂಸ್ಕೃತಂ ಸಮ್ಯಕ್ ಅಧೀತವಂತಃ ಸಂಸ್ಕೃತಸ್ಯ ಸ್ವರೂಪಂ ಸಮ್ಯಕ್ ರೂಪೇಣ ಮನಸಿ ಸ್ವೀಕೃತವಂತಃ ತೇಷಾಂ ತಸ್ಯ ಶಬ್ದಶ್ರವಣೇನೈವ ಕಶ್ಚನ ಆನಂದಃ ಜಾಯತೆ. ಸಂಸ್ಕೃತಂ ತಾದೃಶಿ ಭಾಷಾ ವರ್ತತೆ. ಸಾಮಾನ್ಯಾನುಭವಂ ಮದೀಯಮನುಭವಂ ಅಹಂ ಕಥಯಾಮಿ. ವಯಂ ಪ್ರಯಾಣ ಪ್ರಸಂಗೇನ ಯತ್ರ ಕುತ್ರಾಪಿ ಗಚ್ಛಂತೋ ಭವಾಮಃ. ಯದಾ ಯದಾ ಕಿಂಚಿತ್ ಕಾಲಾನಂತರಂ ವ್ಯಕ್ತಿದ್ವಯಂ ತು ತೂಷ್ಣೀಂ ಸ್ಥಾತುಂ ನ ಶಕ್ನೋತಿ ಅತಃ ಕೋಪಿ ವಾರ್ತಾ ಪ್ರಸಂಗಸ್ತು ಭವತ್ಯೇವ ತದಾನೀಂ ಭವತಾ ಕಿಮಧೀತಂ ಕಿಂ ಕ್ರಿಯತೆ ಇತ್ಯಾದಿ ಪ್ರಶ್ನ ಸಂದರ್ಭೇ ಯದಿ ಕದಾಚಿದಪಿ ಅಹಂ ಸಂಸ್ಕೃತಮಧೀತವಾನ್ ಇತಿ ಕಥಯಾಮಿ ಸ್ಮ ಸಪದಿ ಪುರಸ್ತಾತ್ ವಿದ್ಯಮಾನ ಜನಃ ಏಕವರ್ಷ ಪರ್ಯಂತಂ ವಾ ವರ್ಷದ್ವಯ ಪರ್ಯಂತಂ ವಾ ವರ್ಷ ಚತುಷ್ಟಯ ಪರ್ಯಂತಂ ವಾ ಅಷ್ಟಮಿ ಕಕ್ಷಾ ಪರ್ಯಂತಂ ವಾ ದಶಮ ಕಕ್ಷಾ ಪರ್ಯಂತಂ ವಾ ಗ್ರ್ಯಾಜುಯೇಷನ್ ಪರ್ಯಂತಂ ವಾ ಸಂಸ್ಕೃತಂ ಸೌಭಾಗ್ಯಾದ ಅಧೀತವಾಂಶ್ಚೇತ್ ಕದಾ ತ್ರಿಂಶತ್ ಚತ್ವಾರಿಂಶತ್ ವರ್ಷೇಭ್ಯ ಪ್ರಾಕ್ ಸ್ವಕೀಯ ಬಾಲ್ಯಾವಸ್ಥಾಯಾಂ ಅಧೀತವಾಂಶ್ಚೇತ್ ಸೌಭಾಗ್ಯಾತ್ ನೂನಂ ಪ್ರತಿಸ್ಪಂದಂ ಯಚ್ಛತಿ ಸ್ಮ ಅಹಂ ಅಷ್ಟಮಕಕ್ಷಾಪರ್ಯಂತಂ ಸಂಸ್ಕೃತಮಧೀತ. ಅಷ್ಟಮಕಕ್ಷಾಪರ್ಯಂತಂ ಸಂಸ್ಕೃತಮಧೀತವಾನ್ ಇತಿ ಕಿಮಪಿ ಕ್ರೆಡಿಟ್ ಭವತಿ ವಾ ಅಥವಾ ದಶಮಕಕ್ಷಾಪರ್ಯಂತಂ ಸಂಸ್ಕೃತಮಧೀತವಾನ್ ಇತಿ ಕಥನಂ ಕಿಮಪಿ ಸ್ವಸ್ಯ ಯಶಸಃ ಕಾರಣಭೂತಂ ಭವತಿ ವಾ. ಏ ಪರಂತು ವದತಿ ಸುನಿಶ್ಚಿತ್ಯ ವದತಿ ಅಥವಾ ಕಿಮಪಿ ನಾಸ್ತಿ ಚೇತ್ ಅಹಂ ಸಂಸ್ಕೃತ ಭಾರತಿ ಶಿಬಿರೇ ಗತ್ವಾ ದಶದಿನ ಸಂಸ್ಕೃತಂ ಏಕ ಶಿಬಿರಾರ್ಥಂ ಗತವಾನ್ ಇತಿ ವಾ ವದತಿ ಯದಿ ಗತವಾಂಶ್ಚೇತ್ ಯದಿ ನೈವ ಗತವಾನ್ ಅನ್ಯಾ ಕಥ ತಥಾಪಿ ಆದರಂ ದರ್ಶಯಿತು ತೂಷ್ಣೀಂ ತಿಷ್ಠತಿ. ಏವಮೇವ ದ್ವೌ ಫಿಸಿಕ್ಸ್ ಪ್ರೊಫೆಸರ್ಸ್ ಅಥವಾ ಅನ್ಯ ವಿಷಯೇ ಯದಿ ಕದಾಚಿತ್ ಏತಾದೃಶ ಸಮ್ಮೇಳನಂ ಭವತಿ
द्वावपि समान विषय अधीतवन्तौ स्याताम् तर्हि किञ्चित् तद्विषयक प्रसङ्गं कुर्वन्ति, परन्तु एवम् अहं ग्राजुवेट् इत्युक्ते अहमपि ग्राजुवेट् इति न कथयति. अथवा अहं बि एस् सि सैन्स् ग्राजुवेट् इत्युक्ते अहमपि सैन्स् अधीतवान् इति न कथयति. हा, कदाचित् सौभाग्यात् उभावपि एकस्मिन् विषये अतीव विशिष्टज्ञानवन्तो भवतः, तर्हि तदीयं ज्ञानस्य विनिमयं कुर्वन्तु. किमर्थम्? तेलुगु इति कथयामः, तेलुगु पठितवान् अथवा हिन्दी इति कथ हिन्दी पठितवान् बाल्ये इत्यादि इत्यादि न कथयन्ति. कारणं किं? काचित् रुचिर्वर्तते, किमपि अनुभवन्ति, वक्तुं न शक्नुवन्ति. सर्वम् अनुभूतं वयं वक्तुं न शक्नुमः. यद्यद् वयम् अनुभवामः तत्सर्वं मुखेन वक्तुं न शक्नुमः. सर्वमिति चिन्तयामः, भाषायां एकस्य पदात् अनुभवस्य कथनं बहु दुष्करम्. अद्यापि वयं बहु क्लेशं तदेव अनुभूतवन्तः, यत् भाषायाः सीमा वर्तते. भाषा अस्मत् मनसि यद्यदस्ति सर्वं प्रकाशयितुं सक्षमा नास्ति, तस्याः अपि सीमाः सन्ति. किञ्चित् प्रकटयति, किञ्चित् बोधयति, किञ्चित् दूरं तस्य साहाय्येन वयं गन्तुं शक्नुमः. तावद्दूरं किमर्थं? गुडो मधुरः, क्षीरं मधुरं, मधु मधुरम्, अत्र कस्यापि संशयो वा विप्रतिपत्तिर्वा नास्ति. तथापि त्रिषु एतेषु द्रव्येषु पारस्परिकभेदं वचनेन कथयतु इत्युक्ते शतवारं द्विशतवारं मधुरं मधुरमित्येव कथयति. गुडस्य माधुर्यापेक्षया मधुनः माधुर्ये किं वैशिष्ट्यं? मधुनः माधुर्यापेक्षया अन्यत्र पयसि माधुर्यस्य किं वैलक्षण्यम् इत्यत्र वयं विशिष्य तत् वाचा प्रपञ्चयितुं न शक्नुमः, परन्तु बालकोऽपि अनुभवितुं शक्नोति. बालकोऽपि माता यदा गुडं ददाति, न मह्यं गुडं नापेक्षते, मधु ददाति. उभयं मधुरमेव, तथापि लघुबालकोऽपि जानाति भेदम्. एवञ्च लघुबालकोऽपि यद्भेदं जानाति तस्यैव वाक् प्रपञ्चयितुं न शक्नोति चेत् तर्हि अनुम् इतः परं वेदान्तादिषु ब्रह्मादीनां ब्रह्मस्वरूपनिरूपणं नाम ब्रह्मानन्दस्य स्वरूपस्य निरूपणं नाम कथं कर्तुं शक्यते, कथं वर्णयितुं शक्यते? अतः वाचां सीमितता अस्ति. अतः संस्कृतस्य स्पर्शमात्रेण, संस्कृतस्य परिचयमात्रेण विलक्षणा कश्च काचित् रुचिः अनुभूयते. सर्वेषां समानतया अस्ति यत् अधिकाधिकं तत्र व्यवसायं कुर्मः, रुचिः अधिकाधिकं वर्धते. एवम् आद्यन्तं संस्कृते जीवामः, विलक्षण अनुभवेव तत्र सञ्जायते. अतः संस्कृतस्य प्रथमदिनादपि आरभ्य यावदधिकं संस्कृतेन वयं सङ्गता भवामः, तावदधिकम् अस्मान् प्रेरयितुम्, अस्माकं मनसि विलक्षणमेकम् आनन्दं जनयितुम्, अस्माकं मनसि सुखविशेषं सन्तोषविशेषं जनयितुं सामर्थ्यं संस्कृतभाषायां वर्तते. कथं तत् सामर्थ्यं, किं रूपम्, एतद् वक्तुं न शक्नुमः. परन्तु अस्ति इति तु एतेन सिद्ध्यति यत् ईषन्मात्रसंस्कृतपरिचयवानपि पुरुषः यदा पुरुषान्तरं पश्यति संस्कृतज्ञं, नूनं कथयति ममापि संस्कृतपरिचयो वर्तते, सपदि कथयति इदानीं किमपि न स्मरामि, इदानीं किमपि न जानामि इत्यपि कथयति. तर्हि स्मरणं किमर्थम्? सन्तोषः, आनन्दः. अतः वयम् आनन्दं, सन्तोषम्, एकां विलक्षणां तृप्तिं सर्वत्र अन्विष्यामः. सा भवति संस्कृतभाषाध्ययनमात्रेण. संस्कृतं कदाचित् एकस्मिन् समये अर्थकरी अपि विद्या आसीत्.
यस्मिन् समये भारते प्रायः पञ्चसहस्राधिकवर्ष इतिहासे अनुस्यूततया कलाः भवन्तु, ज्ञानं भवतु, व्यवहारः भवतु, कोर्ट् व्यवहारं नाम कोर्ट् लैण्ड् ज्यूरिस्प्रुडेन्स् इति व्यवहारशब्देन उच्यते, ज्यूरिस्प्रुडेन्स् भवतु अथवा राजनीतिः भवतु, पब्लिक् अड्मिनिस्ट्रेशन् भवतु, रसायनादिशास्त्राणि भवन्तु, वैद्यादि चिकित्सादर्शनानि भवन्तु, अदृष्टविषयकदर्शनानि भवन्तु, तात्त्वविषयकविचारादिकं भवतु, सामान्यजनजीवनप्रक्रियाविषयकं भवतु, नाम कथं स्नानं करणीयं, कथं भोजनं करणीयं, कथं वस्त्रं धर्तव्यम् इत्यादि सामान्यजनजीवनस्य कोर्स् धर्मशास्त्रं भवतु, सर्वमपि भारते प्रायः पञ्चसहस्रसंवत्सरात् अपि अतिरिक्तकालात् संस्कृते भवति स्म, प्रतिजनं संस्कृतं जानाति स्म, प्रतिव्यवहारः ज्ञानं विज्ञानं दृष्टविषयकं सर्वमेतदहं कथितवान्, अदृष्टविषयकं तु बहु वर्तते, दृष्टञ्च अदृष्टञ्च ज्ञानं भिन्नं भवति, दृष्टाः पुरुषार्थाः केचन वर्तन्ते, दृष्टपुरुषार्थो नाम कः, भोजनं क्रियते चेत् तृप्तिर्भवति, शरीरस्य स्वास्थ्यं भवति, दृष्टपुरुषार्थः, भगवद्भजनं क्रियते चेत् किं भवति, अदृष्टपुरुषार्थः, किं भवति इति वक्तुं न शक्यते, न किमपि दृश्यते, भजनतः पूर्वं यो देवदत्तः भजनानन्तरमपि स एव देवदत्तो भवति, परन्तु भोजनात् पूर्वं यो देवदत्तः भोजनानन्तरं देवदत्ते किञ्चित् परिमा दृष्टभेदो वर्तते, पुनः द्वितीयवारं भोजनं यच्छामश्चेत् न खादति, धावति, मास्तु मास्तु इदानीमेव अधिकं भुक्त्वान् इतः परं खादितुं न शक्नोमि इति ततः धावत्येव, अतः दृष्टं प्रयोजनं वर्तते, अतः दृष्टम् अदृष्टं ज्ञानं विज्ञानं लोकज्ञानं इहलोकज्ञानं परलोकज्ञानम् अतिलोकज्ञानम्, इहलोकः परलोकः अतिलोकः, अतिलोको नाम किं, लोकस्य कथैव नास्ति, प्रत्यक्षादि साधनानां कथैव नास्ति, प्रमाणानां कथैव नास्ति, सोपि कश्चन लोको वर्तते, सत्यलोकः आनन्दलोकः ब्रह्मविषयकविचारः, एतेषु सर्वेष्वपि भारतदेशेन पञ्चसहस्रसंवत्सरात् अपि अधिककालेन अस्माकम् इतिहासः, महापुरुषाणां चरित्राणि, महापुरुषाणां जीवनप्रकारः, विस्तृतविश्लेषणं, साङ्गोपाङ्गं विश्लेषणं सर्वं संस्कृते निहितं वर्तते, अतः संस्कृतं यावत्पर्यन्तं तादृश सर्वात्मना माध्यममासीत् तदा राजभाषापि संस्कृतमासीत्, यदा राजभाषा संस्कृतं भवति, यदा ज्ञानभाषा संस्कृतं भवति, यदा विज्ञानभाषा संस्कृतं भवति, तदानीं सा अर्थकरी भाषा अपि आसीत्, सौभाग्यवशाद्वा दुर्भाग्यवशाद्वा न जानीमः अद्य सा स्थितिः संस्कृतस्य नास्ति, नास्ति इत्येव वक्तव्यं, यतोहि तत् स्थानं भाषान्तरैः आक्रान्तं, अस्तु नाम भाषायाः प्रयोजनं किम् इति कथयामश्चेत् प्रायः सर्वे कथयन्ति कम्युनिकेशन् इति कथयन्ति, भावविनिमयार्थं भाषा इति कथयन्ति, भावविनिमयमात्रं वा भाषा, नहि, अस्माकं चिन्तने भावविनिमयः अपि अभिप्रायविनिमयोऽपि भाषायाः प्रयोजनं सत्यं, परन्तु तावता संस्कृतविज्ञानिनः अन्यत् बहु उक्तवन्तः यत् धर्मसिद्धिः, धर्मः भाषामुखेन सिद्ध्यति इति अस्माकं सिद्धान्तो वर्तते, लोके यस्य कस्य अन्यस्याः कस्याः अपि भाषायाः विषये तज्ञाः धर्मसिद्ध्यर्थं भाषा इति न कथयन्ति,
तां प्रकटनार्थम् इति कथयन्ति, पुस्तकलेखनार्थम् इति कथयन्ति, अथवा शिक्षा माध्यमभूता भाषा भवति इत्यादि इत्यादि एव कथयन्ति, धर्मसिद्धिर्थ न कथयन्ति। भगवान् पतञ्जलिः कथयति साधुशब्दप्रयोगेण धर्मसिद्ध्यति, असाधुशब्दप्रयोगेण अधर्मः। पुण्यपापसम्बन्धः भाषायाः यस्याः कस्याश्चिदस्ति चेत् संस्कृतस्य वर्तते इति वयम् अनादिकालात् विश्वसिमः, वयम् एवमेव प्रवृत्ताः वर्तामहे। अतः एषा भाषा भावविनिमयार्थमपि भवति, धर्मार्थमपि भवति। तर्हि संस्कृतभाषा दृष्टप्रयोजनार्थमपि भवति, अदृष्टप्रयोजनार्थमपि भवति। कदाचित् एतादृशविषमस्थितौ इदानीं किं जातं, शैक्षणिकमाध्यमं संस्कृतम् इति प्रायः नास्ति। संस्कृताधारितराजतन्त्रं वा अर्थतन्त्रं वा नास्ति, तेन सेवादि अवसराः संस्कृतभाषायाम् अतीव विरलाः, सत्यम् अङ्गीकर्तव्यम्। तर्हि जीवनस्य तात्पर्यं सेवा, जीवनस्य तात्पर्यं मुद्रपूरणमात्रं, भावविनिमयमात्रं भवति चेत् संस्कृतम् अधिकम् अपेक्षते इति वक्तुं न शक्नुमः। परन्तु वयं केनापि बहुभिः अन्यैर्विषयैः सम्बद्धा भवामः, भावेन सम्बन्धो वर्तते, अभिमानेन सम्बन्धो वर्तते, दृष्टेन पुण्यपापेन सम्बन्धो वर्तते, ईश्वरेण सम्बन्धं वयं कल्पयामः। अस्माकं संस्कृतिः जीवनपद्धतिः तेन वयं सम्बद्धा भवामः, अस्माकं पारिवारिकमूल्यानि तैस्सह वयं सम्बद्धा भवामः। एवम् अस्माकं सम्बन्धाः न केवलं सेवा, न केवलम् अर्थसम्पादनं, न केवलं व्यवहारनिर्वहणम्, एतावन्मात्रम् अस्माकं जीवनमिति किं वयं वक्तुं सिद्धाः स्मः? एतावन्मात्रमेव यदि जीवनं भवति तर्हि तत्र सङ्घे, तत्र समाजे सभ्यतायाः नाशे एव सिद्धा, सभ्यता इत्येव न भवति। अतः अन्य इतरविषयसम्बन्धार्थम् अस्माकम् उत्तममार्गदर्शनं कर्तुं संस्कृतभाषा प्रवर्तते। अपि च तस्यां भाषायां स्पष्टता अस्ति, अस्माकं चिन्तनं सर्वं निहितं वर्तते। कदाचित् तत्र विद्यमानं तत्रापि विज्ञानांशाः बहवस्सन्ति। एतावता कालेन अभिवृद्धेन विज्ञानेन संस्कृते प्रतिपादितानां बहूनां वैज्ञानिकतत्त्वानां स्थिरीकरणं जातम्। अप एव ससज्जादौ इति, अपः एव सृष्टेः सृष्टिकर्तुः प्रजापतेः प्रथमा सृष्टिः, आपः एव, आपः एव इति अस्माकं वेदे उक्तं, पुराणे उक्तं, मनुधर्मशास्त्रे उक्तं, कालिदासेनाप्युक्तं, या सृष्टिस्रष्टुराद्या। एतेषां कालः कः? वेदस्य कालः न जानीमः, पुराणानां कालः न्यूनातिन्यूनं त्रिसहस्रसंवत्सरेभ्यः प्राक्, मनुधर्मशास्त्रमपि न्यूनातिन्यूनं द्वादश पञ्चदशशतसंवत्सराणां प्राक्, द्विसहस्रवर्षेभ्यः प्राक् मनुधर्मशास्त्रं, कालिदासोऽपि प्रायः द्विसहस्रवर्षप्राचीनः। तदारभ्य वयं कथयन्तः स्मः सृष्टेः सृष्टि आरम्भतः अनन्तरं प्रथमं जलमेव सृष्टं वर्तते, सर्वमिदं जलमयमासीत्, ततः एव इतरेषां तद्भूतानाम् उत्पत्तिर्जाता इति वेदमारभ्य कालिदासपर्यन्तम् इत्युक्ते वर्षसहस्रद्वयपूर्वं वयं चिन्तितवन्तः स्पष्टरूपेण, अथवा बहुकालात्। इदानीं विज्ञानिनां का कथा? प्रथमं वा जलमित्येव वा अन्यत् किमपि ते कथयन्ति वा?
విజ్ఞానినః జలమేవ ప్రథమం సృష్టమిత్యేవ కథయంతి. ఇత్యుక్తే అస్మత్ కదాచిత్ సంవాదోపి వర్తతే అద్యపర్యంతం సృష్టి ప్రళయాది విషయేషు ఇతరేష్వపి ఖగోళ భూగోళాది సందర్భేషు యద్యదుక్తం పంచీకరణ ప్రక్రియ ఇది కాచిత్ ప్రక్రియ వర్తతే. వేదాంతినః జానంతి వేదాంతం ఏ అధీతవంతః పంచీకరణమిది త్రివృత్కరణమిత్యపి ప్రక్రియ వర్తతే. నామ ప్రథమం సూక్ష్మభూతానాం పంచానాం ఉత్పత్తేః సృష్టేః అనంతరం ఏకైకస్మిన్ భూతే భూతాంతరాణాం సన్నివేశః భవతి. ఇత్యుక్తే తర్హి తస్య భూతస్య భూతం నామ భూత పిశాచః న భూతం నామ ఎలిమెంట్స్ పృథివీ పృథివీ జలం వాయు భూతం భూతమితి కథయామి యదా భూత ప్రేత పిశాచాదిషు మనః గచ్చతి చేత్ కఠిన కాఠిన్యమాయ తన్న ఏదో భూతం నామ పృథివీ జలం వాయు అగ్ని ఆకాశ పంచభూతాని ఖలు పంచభూతేషు అర్థాంశ స్వాంశ అర్థాంశ 50% స్వాంశ పృథివీ ఇత్యుక్తే పృథివ్యంశ 50% అన్యం అర్థాంశ ఇతరేషాం చతుర్ణాం భూతానాం వనైత్ పోర్షన్ యోజయిత్వా సిద్ధ్యతి. వాయోః వనైత్ అగ్నేః వనైత్ జలస్య వనైత్ ఆకాశస్య వనైత్ పృథివ్యామస్తి ఇది పంచీకరణం ఉపనిషత్ ఉపనిషత్సు ప్రతిపాదితం వర్తతే. కిమిదం విజ్ఞానేన సంవదతి వా వివదతి విజ్ఞానేనాపి ఇదం సంవదతి. అతః అస్మాభిః ప్రతిపాదితాః పరీక్ష్య ప్రతిపాదితాః విజ్ఞానాంశాః ఏకేచన అపి అద్యపర్యంతం అభినవ విజ్ఞానేన న అన్యథా కృతా న నిషిద్ధా న దోషదర్శనం తత్ర కృతం వర్తతే ఏతత్క్షణపర్యంతం. అస్మాభిః ఇదం జ్ఞాయతే స్మ కృష్ణయజుర్వేదే ఏవ ఉల్లేఖో వర్తతే సూర్యో నామ జ్వలన్ కశ్చన పదార్థః ఇతి వయం జానీమః. అపి చ నక్షత్ర గ్రహయోహో భేదం వయం వేదకాలాత్ జానీమః. వేదకాలో నామ అభినవ సైన్స్ మధ్య నక్షత్ర గ్రహాణాం భేదః ఇదమిదానీం సంపన్నః. అపి చ కేవలం సౌర యత్ సౌరమండలం యదస్తి ఇదమేకం న అనేకాని సౌరమండలాని సంతి ఇతి కృష్ణయజుర్వేదే ఉల్లేఖో వర్తతే. క్వచిత్ సప్త సూర్యాణాం ఉల్లేఖో వర్తతే సూర్యాః సప్త సంతి ఇతి ఉల్లేఖః అస్తి. ఏతావత్ పర్యంతం విజ్ఞానేన నామగతం కదాచిత్ కాలాంతరే తదపి విజ్ఞాన విజ్ఞానినః అన్వేషణం కృత్వా స్థిరీకుర్యుః. ఏతాదృశ దృష్ట అదృష్ట విషయక విచారాః బహవః సంతి. న కేవలం తత్ కేవలం విజ్ఞానేన జనజీవనం సమాజస్య జీవనం సంపన్నం భవతి అథవా విజ్ఞానాతిరిక్తమపి కించిత్ అపేక్షతే. కేవల విజ్ఞానమాశ్రిత్య కిం పారస్పరిక మానవీయ సంబంధ సిద్ధ్యంతి. పారస్పరిక మానవీయ సంబంధ సిద్ధ్యర్థం కేవలం విజ్ఞానమాత్రమలం అథవా విజ్ఞానేతరమపి కించిత్ అపేక్షితం. తత్ర మార్గదర్శనం కః కరిష్యతి తత్ర యోగ్యో మార్గ కః అయోగ్యశ్చ మార్గ కః. ఇదానీం మానవత మానవజాత్యా అనుభూయమానానాం బహువిధానాం ప్రశ్నానాం మూలభూతాని కారణాన్ని కుత్ర సంతి కిమర్థం వయం ధనమస్తి యానమస్తి సుఖమస్తి వాతావరణస్య సమతౌల్యం వర్తతే సర్వం సాధయితుం శక్నుమః బహిః హిమపాతో భవతి అంతః సుఖేన వయం ఉపవేష్టుం శక్నుమః ధావితుం శక్నుమః
एतादृशस्थितौ वयं प्रकृतिमपि पराजित्य वयं स्वकीयसौविध्यानि कल्पयन्तः स्मः, तर्हि किमर्थं कष्टम् अनुभवन्ति जनाः? किं जातं? केन कारणेन कष्टम् अनुभवन्ति? इदं सर्वं कुत्रापि रहस्यं निहितं वर्तते. अतः केवलविज्ञानम् एव सर्वस्यापि प्रश्नस्य समाधानं दातुं न प्रभवति. बहूनि सन्ति. मानवीयजीवनं बहुमुखं वर्तते. तत्र दृष्टं बहु ज्ञानविज्ञानमस्ति, एवमेव अदृष्टमपि बहु ज्ञानविज्ञानं वर्तते. दृष्टोपायार्थं कदाचित् संस्कृतेतरभाषायाम् अस्माकम् उपायाः प्राप्यन्ते, तथापि अदृष्टक्षेत्रे तु संस्कृतं विना अन्या गतिर्नास्ति. अपि च प्रायः अदृष्टविषये इतर संस्कृतेतरक्षेत्रे कुत्रापि ग्रन्थे अस्ति, केनाप्युक्तम् इति कारणद्वयेन तत् तथैवेति स्वीकरणीयं भवति. प्रायः तथैव. अहं नामोल्लेखपूर्वकं न कथयामि, परन्तु एवमेव भवन्तः ज्ञातुं प्रभवन्ति इति मन्ये. तत्र अस्ति, तस्मादेवमेव. कुत्रचित् भूमिः समतला वर्तते इति आसीत्, भूमिः समतला नासीत् अपि तु गोलाकारतया वर्तते इति कश्चित् विज्ञानी अवगतवान्, दृष्टवान्, अनुभूतवान्, परीक्षितवान्, सिद्धान्तीकृतवान्. तस्य मरणमभवत्. स मारितः. कुतः? अस्माकं प्रत्ययविरुद्धं. एष कथयति विज्ञानी, एष बध्यः इति वदा आसीत्, वयं जानीमः. महापुरुषाः एव मारिताः आसन्. कुतः? तेषां विश्वासाधारितचिन्तनस्य प्रतिकूलं किमपि उक्तवन्तः ते. परन्तु वयं किं कुर्मः जानीमः? वेदः किं वदति? श्रोतव्यो मन्तव्यो निधिध्यासितव्यः इति कथयति. वेदः अस्माकं प्रमाणभूतग्रन्थः. वेदेन किञ्चित् वस्तु प्रतिपाद्यते. वेदेन प्रतिपादितं वस्तु एवमेव स्वीकरणीयं, तत्तथैव स्वीकरणीयमिति वेदो न वदति. वेदेन प्रतिपादितं वस्तु स्वकीयचिन्तनतर्कबलेन मनुष्यबुद्ध्या मन्तव्यमिति वेद एव वदति. श्रोतव्यो मन्तव्यो निधिध्यासितव्यः. अनन्तरं पुनः तत्र ध्यानं करणीयमिति वदति. तदनन्तरं साक्षात्कारः इति कथयति. निश्चयज्ञानं तदनन्तरमिति कथयति. एवञ्च अस्माकम् अदृष्टविषयेपि कुत्रापि विश्वासाधारितभावना नास्ति. वयं ब्रह्म ब्रह्म इति कथयामः, असत्यं किमपि न वदामः. ब्रह्मणः लक्षणं किम्? एकवारं विचार्य वेदात्मो नाम अदृष्टमेव खलु. पण्डितजनाः मादृशाः स्वोदरपूरणाय अथवा स्वयशसे किमपि किमपि विद्यमानम् अविद्यमानं कथयन्ति, स एव खलु वेदान्तः. लोके तु एवमेव भवति. एवं नास्ति. अस्माकं ब्रह्मलक्षणं पश्यन्तु कियद् वैज्ञानिकं वर्तते, नाम कियद्दूरं सङ्गतमस्ति. अदृष्टविषयकविचारः न तु दृष्टार्थविषयकविचारः. किञ्चिदहम् उल्लेखं कृतवान् द्वित्राणां दृष्टेषु विषयेषु. दृष्टविज्ञानविषये, दृष्टविज्ञानविषये अहम् अधिकाधिकारी नास्मि, अतः तत्र बहु न वदामि. परन्तु इदमेव वदामि, अद्यपर्यन्तं वेदेषु, पुराणेषु, धर्मशास्त्रेषु, स्मृतिषु यानि यानि वैज्ञानिकतत्त्वानि प्रतिपादितानि तेषां खण्डनं तु अद्यपर्यन्तम् अभिनवविज्ञानेन न कृतम्. बहुकालपर्यन्तं पर्यावरणविषये चिन्तनं नासीत् बहूनां विज्ञानिनां. परन्तु आदितः पर्यावरणं
स्म प्रकृत्या सह संगतो भूत्वा एव सर्वं करणीयम् इति कथयति स्म अस्माकं धर्मशास्त्रग्रन्थः। जानन्ति भवन्तः यदि कोऽपि अनपत्यः पुरुषो भवति तर्हि सरसः तटे एकं वृक्षम् आरोपयति चेत् पुनः